ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतोदीरवे नमः नमस्ते सुधन्वने बाहुभ्यामुदते नमः यादिषु शिवतमः शिवं बभूवते धनुः शिवासरव्याय तपदयानो रुद्रमृडया यादे रुद्रशिवा तनोरघोरापावहारिणी शिवांगमाहिकुं से पुरुषं जगते शिवेन सर्वं जगते लक्ष्मणं समनासते अध्यवोदिवक्तात्मसमाधेव्याभिषये अहेरस्त सर्वाण्यभयं सर्वाच्चयार्धान्यः असौर्यस्ताम्राण्डवसुमङ्गलः असव्यावसर्पदिनीलग्रीवो विलोहितः उदैनं गोपादृषन्नदृषन्दहार्यः उदैनं विश्वाभूतानि दृष्टोमडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय अथो ये सत्त्वानोऽहन्देभ्यो नमः मुञ्जधन्वनस्तो भयोरात्रियोद्या याश्रयत्रैषवपराजा भगवोप अवदत्यधनस्त्वं सहस्राग्रगते विधे भेदहिल्यानां मुखाधिमानं सुमना भव अमेहन्नस्येषवापुरस्य निषङ्गतिः यादे हेतुर्मे दत्तमास्ते भूवते घ्नः तया अस्मान् विश्वस्तमयत्मया परिपूजा बृहत्ते स्वाध्यायानादाय हितुमे परिदे धन्वना हेतरस्मान् रक्तविश्रुतः अथो येषुस्तवारे अस्मन्निधेहितं नमो हिरण्यभावे सेनान्ये दिशान्तपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः बभ्रुजाय व्याधिनेन्द्राणां पतये नमो नमः हरिकेशायोपवेदिने पुष्टानां पतये नमो नमः भवस्य हेत्ये जगदां पतये नमो नमः रुद्राय द्राविणे क्षेत्राणां पतये नमो नमः रोहिदाय सपतये वृक्षाणां पतये नमो नमः मन्त्रणे वाणिजाय कक्षाणां पतये नमो नमः भुवन्दये वारिमद्गदाय उडनीनां पतये नमो नमः उच्चैर्घोषाय कन्दयते पत्नीनां पतये नमो नमः कृष्णवीराय धावते सत्त्वनां पतये नमः स्तेनानां पतये नमो नमो निषङ्गिने हिमते तस्कराणां पतये नमो नमो वञ्जते परिवञ्जते निचेरवे परिचरायारण्यानां पतये नमो नमः श्रीगाविद्वरिघाकुं सद्भ्यामुष्णतां पतये नमो नमः श्रीमद्भ्यो धन्वादिभ्यश्च वो नमो नमः जन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयुष्यभ्यश्च वो नमो नमः स्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च वो नमो नमः सभद्भ्यो धाभ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमः श्वेभ्यो सुपतिभ्यश्च वो नमः अमाव्याधिनेभ्यः विध्यन्तेभ्यश्च वो नमो नमः उपनाभ्यश्च गुंहतेभ्यश्च वो नमो नमः उत्सेभ्यः सपतिभ्यश्च वो नमो नमः व्रातेभ्यः व्रातपतिभ्यश्च वो नमः विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः ऋद्भ्यर्धेभ्यश्च वो नमो नमः रथेभ्यर्धपतिभ्यश्च वो नमो नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो नमः कर्तृभ्यश्च सङ्गहेतुभ्यश्च वो नमो नमः दक्षभ्योऽर्धकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जितेभ्यश्च वो नमो नमः ईशकृभ्यः धम्मकेभ्यश्च वो नमो नमः मृगेभ्यः शनिभ्यश्च वो नमो नमः श्वाभ्यः श्रवतिभ्यश्च वो नमः कपर्दिने दव्येशाय नमः सहस्राक्षाय शरधन्वने नमः विट्टाय नमः मेरुक्रमाय हस्वाय वामनाय नमः बृहते वर्षीसे नमः वृद्धाय संवर्धने नमः अग्र्याय प्रथमाय नमः शीघ्राय शीभ्याय नमः ओम्याय जावस्वन्याय नमः सौभस्याय जद्वीप्याय नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय जावरजाय नमः मध्यमाय जावगल्भाय नमः जगन्याय बुद्धियाय सोभ्याय च प्रतिशर्याय नमो याम्याय च क्षेम्याय श्लोक्याय जावसान्याय नमो वन्याय च कक्ष्याय नमः श्रवाय च प्रतिश्रवाय चाश्रुताय नमः शूराय जावभिन्दते नमः वर्मिणे च वरोधने नमः विल्मने च कवचने नमः मोदुन्दुभ्याय जान्याय नमः धत्वे च प्रमथाय नमः धूताय
च प्रहिता तीक्ष्णाय वेदाय धुनाय नमः स्वाध्याय च धन्वनाय नमः सुत्याय च पथ्याय नमः काट्याय सूद्याय च रज्याय नमो नाद्याय च वैखण्डाय नमः कूप्याय च वद्याय नमः उष्याय च मेघ्याय च विद्युत्याय नमः ईध्याय च तप्याय नमः वात्याय च रेत्म्याय नमः वातव्याय नमः सोमाय च रुद्राय नमस्ताम्राय च अरुणाय नमः गंगाय च पर्वतये नमः उग्राय च भीमा अग्रे वधाय च दूरे वधाय नमः अम्बे च हनीय च नमः वृक्षेभ्यः शिवाय शिवदराय नमस्तीर्थ्याय च कूल्याय नमः पार्याय च प्रतरणाय च उत्तरणाय नमः आधार्याय च लाद्याय नमः षष्प्याय च भेन्याय नमः श्रीगत्याय च नमः यिन्याय च प्रबध्याय नमः इवमुह्याय च क्षयनाय नमः कपर्दिने च पुलस्तये नमः गोष्ठ्याय च ह्याय जयाय नमः नमः पावं द्रव्याय रस्याय नमः शुष्क्याय च हरित्याय नमः लोप्याय च लोप्याय नमः ऊर्व्याय च सोम्याय नमः पर्याय नमः नद्याय नमः भगवानाय नमः वाक्यरिकेभ्यो देवानागुम्भदयेभ्यो नमः विक्षीणकेभ्यो नमः विजन्मत्येभ्यो नमः निरतेभ्यो नमः निपद्येभ्यः येषां पुरुषाणां येषां पशूनां माभैर्मा रोमो येषां गिन्धरां यादे रुद्रशिवाद्रो शिवा विश्वाभैर्जे शिवा रुद्रस्य भैर्जेदयानां रजीवसे मागुमुद्राय वसे कमद्ने क्षयद्दीराय प्रभरामहे मतिं यथा नश्यमहद्विपदे द्विपदे विश्वं मुष्टङ्गामे अस्मिन्नादरं मृडानोद्रोदनामहे सदिक्षयद्दीराय नमसा विधेमुदे यच्छन्दयोश्चमुदाय देवदादश्यामरुद्रप्रणीतौ मानो महान्तमधुमानो ब्रह्माणो उक्षन्दमधुमानोक्षितं मानवधे पितरं व्यामानत्नवोद्रयेभ्यः मानस्योगेणयमानायुष्मानो गोष्मानो श्वेदीर्घः वीरान् मानोर्त्रभाग्योदेवदेमुते आरात्ते गोघ्नोदपुरुषज्ञे खयद्वीराय नमस्मेते रक्षायिनोदेवयाय समयच्छद्वरः स्तुहि श्रुतङ्गर्धः दैवानं मृगन्नभयोपहात्मग्रम् परिणार्द्यस्य यदवनक्वैत्वयः अवस्यामघवद्भक्तनुत्तमेत्वत्तोकाजनयामिडया मेधोत्तमशिवतमशिवानः सुमना क्रमे वक्षाय धन्विधायुक्तिमसानादिरपिनागम्भिर्भजागैः वीर्यविदाय नमस्तेऽस्तु भगवः यात्ते सहस्रकं वेदयान्नमस्मन्नवबन्धुताः सहस्राणि सहस्राभावस्तुवेदयः राजानीशानो भवपराजीनामुखाविधि सहस्राणि भूम्यां देहां सहस्रयोजनेव धन्वानजन्मसि अस्मिन् महत्यमवेन्दरिक्षे भवादि नीलग्रीवादिगन्धाः सर्वाधक्तमादराः नीलग्रीवादिगन्धायुवकमुद्रापश्रुताः ये नीलग्रीवा विलोहिताः ये भूतानामधिपतिवर्धिनः येऽन्ये विविध्यन्ति पात्रे विपदोदनान् ये ये तीर्थानि प्रदन्ति शिखावन्तोऽनुषङ्गिनः तेषाकं सहस्रयोजने धन्वान् जन्मसि अमोद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिव्येषः तेभ्यो नमस्ते नाम्रयन्ते विष्णुश्चनाद्वेक्षं भोजं भेदां त्र्यम्बकञ्जामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां त्योर्मुक्षीयमामृतात् भवे भवे नादि भवे भवत्सुमा भवोद्भवाय नमः ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणाधिपति ब्रह्मा मे